नमस्ते प्रिय प्रेक्षकाः अत्र कल्याणवर्मणः सारावल्याम् उद्धृतः चतुर्ग्रह योगविषयः एव अहमत्र चर्चां कुर्मे। अत्र योगविषये समागताः ग्रहाः द्वौ शुभग्रहौ द्वौ पापग्रहौ स्तः। अत्र शुभग्रहयोः बुध गुरु ग्रहौ आगच्छतः, पापग्रहयोश्च रवेः पुत्रः शनिश्च आगच्छतः। अस्मिन् योगे जातः नरः कीदृशः भवति इति आचार्यः सविस्तरं प्रतिपादयति। आदावेव भवन्तः श्लोकं पठन्तु। क्लीबाचारो मानी कलहरुचिः सहजवान् निरुत्साहः अर्कार्की बुध सुरेढ्यैः एकस्थैर्जायते पुरुषः। अत्र प्रथमपादभागे एव अस्मिन् योगे जातः नरः क्लीबाचारः भवति। अत्र क्लीबानाम् आचारः यस्य सः क्लीबाचारः सः पौरुषः भवति। सः क्लीबानाम् आचारेषु हिजडारूपयुक्तः पुरुषः इव आचरति। अतः एव क्लीबाचारः इत्युच्यते, नपुंसकः इत्यर्थः। पौराणिककाले एव भवन्तः जानन्ति, महाभारतयुद्धे शिखण्डी अत्र युद्धमुखे आगत्य युद्धस्य नियन्त्रणं करोति। अतः एव भीष्मशपथः अहं शिखण्डिना साकं न युध्यति इति भीष्मशपथस्य पश्चात्तलेव तत्समये अर्जुनः स्वबाणेन महावीर्यं भीष्मपितामहं वधित्वा युद्धस्य गतिः एव पूर्णतया परिवर्तनं कृतवान् आसीत्। अतः परं सः क्लीबयुक्तः भवति, सः मानी भवति, मानमस्य अस्ति इति मानी, सः मानयुक्तः भवति, अभिमानी भवति, पुनः सः कलहरुचिः भवति। कलहे रुचिः यस्य सः कलहरुचिः सः अस्य कलहवासना द्रष्टुं शक्यते एतज्जनस्य। पुनः सः सहजवान् भवति, सः सहजः अस्य अस्ति इति सहजवान्, सः सहोदरयुक्तः भवति। पुनः सः उत्साहरहितः भवति, सः अनुत्साही भवति। निर्गतः उत्साहः यस्मात् सः निरुत्साही, सः उत्साहरहितः भवति इत्यर्थः। एषः योगः अस्मिन् चतुर्ग्रहयोगे आचार्यः विशदीकरोति। धन्यवादः।